वागीसम्परीणीयते देवो देवेषु यज्ञयाः परित्रविष्यध्वनय्याग्निरचीरीव आदेवेषु प्रयोदधात् परिवाजापतिः कविरग्निर्हव्यान्यक्रमीत् तथरत्नानि दाशुषे अयेऽस्मिञ्जाये पुरोधैर्वाते सा विद्यते इमामित्वदुम्भानः अस्याघारीवजीवातोऽग्नेरीशीतमत्याः दिग्मजं भस्य मेघषाः समर्पन् तन्नसानसिमारुषन्न दिवश्शिषम् वरवर्जन्ते दिवे दिवे बोधर्जन्माहरिभ्यां कुमारः साह देव्यः अच्छानहूत उदारम् उदत्याय जगाहरी कुमारात् साह देव्यात् प्रयाता सज्जाताते एष वां देवावश्विना कुमारः साह देव्यः दीर्घायुरस्तु सोमाकः तैयुवं देवावश्विना कुमारं साह देव्यं दीर्घायुषं कृणोतना हर